नमः शम्भवे च अग्निहोत्रात्मने अङ्गुष्ठाभ्याम् नमः मयो भवेत दर्शपूर्णमासात्मने तर्जनीभ्याम् नमः नमः शङ्कराय च चातुर्मास्यात्मने मध्यमाभ्याम् नमः मयस्कराय च निरूढपशुबन्धात्मने अनामिकाभ्याम् नमः नमः शिवाय च ज्योतिष्ठोमात्मने कनिष्ठिकाभ्याम् नमः शिवतराय च सर्वकृत्वात्मने करतलकरपृष्ठाभ्याम् नमः नमः शम्भवे च अग्निहोत्रात्मने हृदयाय नमः मयो भवे च वर्षपूर्णमासात्मने शिरसे स्वाहा नमः शङ्कराय च चातुर्मास्यात्मने शिखायै वषट्